श्री आदित्य कवचम् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यम् ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचम् सदा घृणिः पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलं पातु तविषाम्पतिः पातो वृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् देदरूपं प्रभाकरः स्तोत्रेणानि सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देव रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठ कृत्कृत्यो भवस्तदा ऋषादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यम् ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचम् सदा घृणिः पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कण्ठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलं पातु तविषाम्पतिः पातो वृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् देदरूपं प्रभाकरः स्तोत्रेणानि सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देव रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं
सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठ कृत्कृत्यो भवस्तदा ऋषादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलं पातु तविषाम्पतिः पातो बृहदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् देदरूपं प्रभाकरः स्तोत्रेणानि सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देव रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठ कृत्कृत्यो भवस्तदा ऋषादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलं पातु तविषाम्पतिः पातो बृहदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् देदरूपं प्रभाकरः स्तोत्रेणानि सन्तुष्टो वालखिल्यादिभिर्वृतः
साक्षादेदमयो देव रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठ कृत्कृत्यो भवस्तदा ऋषादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यम् ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलं पातु तविषां पतिः पातो वृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् देदरूपं प्रभाकरः स्तोत्रेणानि सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देव रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठ कृत्कृत्यो भवस्तदा ऋषादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यम् ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशम् सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु
सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तंडो गलं पातु तविषां पतिः पातो वृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं किंचित् देदरूपं प्रभाकरः स्तोत्रेणानि सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देव रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणास्तापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठ कृत्कृत्यो भवस्तदा ऋषादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तंडो गलं पातु तविषां पतिः पातो वृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मक स्वामिन् नारायण जगत्पते अयातयामं तं किंचित् देदरूपं प्रभाकरः स्तोत्रेणानि सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देव रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणास्तापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयं शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठ कृत्कृत्यो भवस्तदा ऋषादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयं तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतं देवासुरः सदा वन्द्यं ग्रहस्य परिवेष्टितं ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु
श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविषां पतिः पातो वृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् देदरूपं प्रभाकरः स्तोत्रेणानि सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देव रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठ कृत्कृत्यो भवस्तदा ऋषादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थ ज्ञान संपन्न सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यम् ग्रहस्य परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचं सदा घृणिः पातु शिरोदेशं सूर्यः फालं च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणं पातु सदा भानुः अर्कः पातु मुखं तथा जिह्वां पातु जगन्नाथः कंठं पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयं पातु भानुमान् मध्यं च पातु सप्ताक्षो नाभिं पातु नभो मणिः द्वादशात्मा कटिं पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जंगे पातु च मार्तण्डो गलं पातु तविषां पतिः पातो वृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् देदरूपं प्रभाकरः स्तोत्रेणानि सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देव रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकं मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठ कृत्कृत्यो भवस्तदा ऋषादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते
वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपर्या भक्त्या वालखिल्यादिभिर्वृतम् देवासुरः सदा वन्द्यम् ग्रहश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन्नाम यः सूर्यकवचम् सदा घृणिः पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणम् पातु सदा भानुः अर्कः पातु मुखम् तथा जिह्वाम् पातु जगन्नाथः कण्ठम् पातु विभावसुः स्कन्धो ग्रहपतिः पातु भुजो पातु प्रभाकरः अहस्करः पातु हस्तो हृदयम् पातु भानुमान् मध्यम् च पातु सप्ताप्शो नाभिम् पातु नभो मणिः द्वादशात्मा कटिम् पातु सविता पातु सक्रिणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्गे पातु च मार्तण्डो गलम् पातु तविषाम्पतिः पातो वृदः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकः स्वामिन् नारायण जगत्पते अयातयामं तं किञ्चित् देदरूपं प्रभाकरः स्तोत्रेणानि सन्तुष्टो वालखिल्यादिभिर्वृतः साक्षादेदमयो देव रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमन् भुवि कृताञ्जलिपुटो भूत्वा सूर्यस्याग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयाम विवर्जितं स्तौ प्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामाश प्रथमं सविता स्वयं तेन प्रथम दत्तेन वेदेन परमेश्वरः याज्ञवल्क्यो मुनिश्रेष्ठ कृत्कृत्यो भवस्तदा ऋषादि सकलान् वेदान् ज्ञातवान् सूर्यसन्निधो इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्यापि सर्वपापः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् इति श्री स्कन्दपुराणे गौरीखण्डे आदित्यकवचं श्री सूर्यार्पणमस्तु। ओम श्री सूर्यदेवाय नमः।